नमस्ते ऋत्रमन्यवर्तोतैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्याम् तते नमः शिवाङ्गिरिक्ताङ्कुरमाहिंसि पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छापतांसि यथा नः सर्वमिज्जगद यक्ष्मो सुमना असत् अद्य वोचतधिवक्ता प्रथमो दैव्योऽभिषगो अहीगुश्च सर्वाण्यम्भगन् सर्वाश्च यातु धान्यः विश्वाभूतानि सदृष्टो मृडगातिनः नमो अस्तु नीरग्रीवागतः साक्षाजमीषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः विज्यन्धनः कमर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्केशव आभुरस्यनिषङ्गतिः या देहेतिर्मीढुष्णमस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्मागानाततार्य तृष्णवे उभाभ्यां कृते नमो बाहुभ्यां तव धन्मने नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालार्थिरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नीलग्रीवाय च श्रीकण्ठाय च नमः कमर्दिने च मुख्यभ्युतकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च श्रीविष्टाय च नमो मेढुष्टमाजेषुमते च नमो ह्रस्ताय च वामनाय च नमो बृहते च ऋषीयते च नमो वृद्धाय च नमोधने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्या ्रभावितोऽवधीरविष्मन्तो नमसा विधेमते आराध्ये गोग्धमुदपूर्षज्ञे क्षयत्रीराय सुन्नमस्मेते अस्तु रक्षा च नो अधिदेव ब्रूह्यथा कनिश्चर्म यच्छद्विवरः आह स्तु हि श्रुतङ्गर्तसलङ्गिवानं मृगन्न भीममुपहत्नमुग्रम् मृडाचरित्रे रुद्धस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः ज्येष्ठ्यन्दमहाधिपत्यञ्जमे मन्यष्टमे पामष्टमेमष्टमेऽम्भष्टमे देवा च मे महिमा च मे वलिमा च मे प्रथिमा च मे वस्मा च मे द्राकुजा च मे वृद्धञ्च मे वृद्धिष्टमे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशष्टमे विशिष्टमे क्रीडा च मे मोदष्टमे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे पथञ्च महर्थञ्च महर्थिष्ट मे कृतञ्च मे कृत्तिष्ट मे मदिष्ट मे सुमदिष्ट मे श्रीराम प्रार्थना रामाय राम भद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीमाञ्जनेय प्रार्थना गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् रामाय नमःमालारत्नम् वन्दे निलात्मजम् श्रीवाल्मीकिप्रार्थना पूजन्तम् राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविता शाखाम् वन्दे वाल्मीकिकोकिलम् श्रीरामचन्द्रपरब्रह्मणे नमः अथ श्रीमद्रामायणे आदिकाव्ये युद्धकाण्डे एकाशीतितमः सर्गः रामभद्रमहेश्वास रघुवीरनृपोत्तमा भो दशास्यान्तकास्माकं रक्षां देहि श्रियञ्च ते विज्ञाय तु मनस्तस्य राघवस्य महात्मनः सन्निवृत्याहवात्तस्मात् संविवेशपुरन्ततः
ॐ श्रीं राम रामाय नमः स्वाहा सोऽनुस्मृत्यवधं देशां राक्षसानां तरस्विनां क्रोधताम्रेक्षणशूरः निर्जगाममहाद्युतिः ॐ श्रीं राम रामाय नमः स्वाहा सहतैर्वानरश्रेष्ठैः अभ्यतावतरावणिम् ॐ श्रीं राम रामाय नमः स्वाहा तद्वानरबलं दृष्ट्वा रावणिः क्रोधमूर्च्छितः कृत्वा विकोशं विस्त्रिंशं मूर्ध्नि सीतां परामृशत् ॐ श्रीं राम रामाय नमः स्वाहा तां स्त्रियं पश्यतां तेषां ताडयामास रावणिः क्रोशन्तीं राम रामेति मायया योजितां रथे ॐ श्रीं राम रामाय नमः स्वाहा गृहीतमूर्धजां दृष्ट्वा हनुमान् दैन्यमागतः शोकजं वारिनेत्राभ्याम् असृजन्मारुतात्मजः ॐ श्रीं राम रामाय नमः स्वाहा तां दृष्ट्वा चारु सर्वाङ्गीं रामस्य महिषीं प्रियाम् अब्रवीत्परुषं वाक्यं क्रोधाद्रक्षोधिपात्मजम् ॐ श्रीं राम रामाय नमः स्वाहा च्युता गृहाच्च राज्याच्च रामहस्ताच्च मैथिली किन्तवैशापराद्धाहि यदेनां हन्तुमिच्छसि ॐ श्रीं राम रामाय नमः स्वाहा सीतां च हत्वा न चिरं जीविष्यसि कथञ्चन वधार्हकर्मणानेन मम हस्तगतोऽस्यसि ॐ श्रीं राम रामाय नमः स्वाहा ये च स्त्रीघातिनां लोकाः लोकबद्धेषु कुत्सिताः इह जीवितमुत्सृज्य प्रेत्यतां प्रतिपत्स्यसे ॐ श्रीं राम रामाय नमः स्वाहा सतां बाणसहस्रेण विक्षोभ्य हरिवाहिनी हरिश्रेष्ठं हनुमन्तं इन्द्रजित्प्रत्युवाचः ॐ श्रीं राम रामाय नमः स्वाहा सुग्रीवस्त्वं च रामश्च यन्निमित्तमिहागताः तां हनिष्यामि वैदेही अद्यैव तव पश्यतः ॐ श्रीं राम रामाय नमः स्वाहा इमां हत्वा ततो रामं लक्ष्मणं त्वा च वानरा सुग्रीवं च वधिष्यामि तञ्चानार्यं विभीषणम् ॐ श्रीं राम रामाय नमः स्वाहा न हन्तव्यात् श्रियश्चेति यद्ब्रवीषि प्लवङ्गमा पीडाकरममित्राणां यत्स्यात् कर्तव्यमेव तत् ॐ श्रीं राम रामाय नमः स्वाहा तमेव मुक्त्वा रुदतीं सीतां मायामयीं तदा शितधारेण खड्गेण निजघानेन्द्रजित् स्वयम् ॐ श्रीं राम रामाय नमः स्वाहा मया रामस्य पश्येमां कोपेन च निषूदिता एषा विशस्ता वैदेही
विफलो वः परिश्रमः ॐ श्रीं राम रामाय नमः स्वाहा ततः खड्गेन महता हत्वा तामिन्द्रजित् स्वयम् हृष्टः सरथमास्थाय विननादमहास्वनम् ॐ श्रीं राम रामाय नमः स्वाहा वानराशुश्रुवुः शब्दम् अदूरे प्रत्यवस्थिताः यादितास्यस्य नदतः तद्दुर्गम् संश्रितस्य च ॐ श्रीं राम रामाय नमः स्वाहा तथातु सीताम् विनिहत्य दुर्मतिः प्रहृष्टचेताः स बभूव रावणिः तम् हृष्टरूपम् समुदीक्ष्य वानराः विषण्णरूपाः सहसा प्रदुद्रुः ॐ श्रीं राम रामाय नमः स्वाहा रामभद्रमहेश्वासा रघुवीरनृपोत्तमा भोदशास्यान्तकास्माकम् रक्षान् देहि श्रियञ्जते इत्यार्षे श्रीमद्रामायणे आदिकाव्ये युद्धकाण्डे एकाशीतितमः सर्गः। श्रीरामचन्द्रपरब्रह्मणे पूर्णाहुतिम् समर्पयामि नमः स्वाहा। जो
अमृतत्वाय जीवसे जाताञ्जनिष्यमाणाञ्च अमृते सत्ये प्रतिष्ठिताम् अथर्वपितुं मे गोपाय रसमन्नमिहायुषे अदब्धायोषि तदनो अविषन्नः पितुं कृणु शग्गस्य पशून्मे गोपाय द्विपादो ये चतुष्पदः अष्टाशभाश्चय इहात्मे ये चैकशभा आशुगाः सप्रथसभां मे गोपाय ये च सभ्या सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासदाम् अहे बुद्धिय मन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः अर्धसामानियजोगोषि सा हि श्रीरमृता सदाम् मानो हि गोसि जातवेदो कामस्वं पुरुषं जगत् अभिप्रदत्न आगहि श्रिया मा परिपातया सम्राजं च विराजं चाभिश्रीर्जातनो गृहे लक्ष्मीराष्ट्रस्य या मुखे तया मा सगो सृजामति ज्योतिष्मतीन् पासादयामिज्योतिष्कृतं पासादयामि ज्योतिर्विदं पासादयामि भास्वत् पासादयामि ज्वलन्तीन् पासादयामि मल्मला भवन्तीन् पासादयामि दीप्यमान् पासादयामि रोचमानान् पासादयामि यजस्रान् पासादयामि बृहज्योतिषं पासाद बोधयन्तीन् पासादयामि जाग्रतीशः सन्दा एतगो सत्तभूतकं सन्तम् सत्तहोते त्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै षष्ठगो होतः प्रत्यशृणोत् षड्भूतो भवत् षड्भूतो हवैनामैषः तं वा एतगो षड्भूतगो सन्तम् याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै पञ्चमगोहोतः प्रत्यशृणोत् स पञ्चहोतो भवत् पञ्चहोतो हवैनामैषः तं वा एतं पञ्चहोतगोसन्तम् पञ्चहोते त्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै चतुर्धगो होतः प्रत्यशृणोत् स चतुर्होतो भवत् चतुर्होतो हवैनामैषः तं वा एतं चतुर्होतगो सन्तमो चतुर्होते त्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः तव ब्रवीत् त्वं वैवेनेदिष्ठगो होतः प्रत्यश्रौषीः त्वयैनानाख्यातार इति तस्मान्नुहैनागुश्चतुर्होतार इत्याचक्षते तस्माच्छुश्रोषपुत्राणामुच्यतमः नेदिष्ठो मुच्यतमः नेदिष्ठो ब्रह्मणो भवति य एवं वेदा बहुवैव अश्वाजे बह्वजाविकाजे बहुव्रीहिजवाजे बहुमाशतिलाजे बहुहिरण्याजे बहुहस्तिकाजे बहुदासपूरुषाजे रजिमध्ये पुष्टिमध्ये बहुराजस्पोषाजे राजा अस्तु इमाञ्जनतागो सङ्गृह्णामीति पादचारुत्तीरशना भवति पादशमासा असम्मत् मौञ्जी भवति ऊर्क्वै मुञ्जा आह ऊर्जमेवावर्णे चित्रानक्षत्रं भवति
कर्म यदश्वमेध समृद्धि एतस्य राज्यमादत्ते यो राजा संराज्यो वा सोमे न गिदते देवस्वामे तानि हविगुंश भवन्ति एतावन्तो वै देवानागुंसवाः स एवास्मै सवान् प्रयच्छन्ति स एनं पुनस्वन् ॐ वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते साङ्गसपरिवार श्री सीता लक्ष्मण हनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः दिव्यमङ्गलनीराजनन्दर्शयामि नीराजनान्तरं शुद्धाजमनीयं समर्पयामि नमस्करोमि श्रीमत् रमण गोविन्दा गोविन्दा नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्मतत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यत्र किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगो समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशको हृदयं चाप्यधो मुखं तिर्यगूर्धमः शाजीरश्मयस्तस्य सन्तता सन्नापयति स्वन्देहमापाततलमस्तकः तस्य मध्ये वह्निशिखा अनियोर्ध्वाप्यवस्थितः नीरतो यतमध्यस्थाद्विद्युल्लेखेव भास्वरा नीवारशोकवत्तन्वीपीताभास्वत्यनूपमा तस्या शिखाया मध्ये परमा आत्माप्यवस्थितः स ब्रह्म स शिवः स हरिस्तेन्द्रः सोऽक्षरः परमस्वराट् ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तस्तरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वगोरुद्रस्त्वं विष्णुस्त्वं ब्रह्म त्वं प्रजापतिः पन्तदापापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरो अथैतं विष्णवे चरुन्निर्वपति यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठति सोऽत्र जुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् आङ्गसपरिवार श्रीसीता लक्ष्मण हनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः पादारविन्दयोः सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि यजनेन बीजयामि स्वभूमा एतस्य राज्यमादत्ते यो राजा संराज्यो वा सोमेन यजते देवसुवामे तानि हवीगोषि भवन्ति एतावन्तो वै देवानागोसवाः त एवास्मै सवान् प्रयच्छन्ति त एनं पुनः सुवन्ते राज्याय देवसु राजा भवति ॐ इषे त्वोर्जे त्वा वायवस्था देवो वस्सविता प्रार्पायतु श्रेष्ठातमाय कर्माणि ॐ धामच्छदग्निरिन्द्रो ब्रह्मा देवो बृहस्पतिः स चेतसो विश्वे देवा यज्ञं प्रावन्तु नः शुभे अङ्गान्यात्मन्भिषजातदश्विनात्मानमङ्गैः समाधात् सरस्वती रामजं राय जनकराज चामनोहराय वामकाभीष्टदाय महितमङ्गलम् रामचन्द्राय जनकराज चामनोहराय वामकाभीष्टदाय महितमङ्गलम् कोशलेशाय मन्दहासदासपोषणाय वासवादिविनुतसर्वरतमङ्गलम्
कोसलेशाय मंदहासदा सपोषणाय वासवादिविनुत वरदमंगलम् चारुकुंकुमोपेतचंदनादिचर्चिताय हारकटकशोभिताय भूरिमंगलम् श्रीजःकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मंगलम् एडुकोंडलवाडा वेंकटरमणा गोविंदा